ओम गजानन गणाध्यक्षं विघ्नाध्यक्षं विनायकं रूपकं प्रमुखं रूपकं रूपकं रूपदीप्तं रूपदेवं दुराध्यक्षं दुराध्यक्षं महागणपतिं नमः मान्यं महाकालं महाबलं हेरमं उपचरणं गणपतिं ब्रह्मं प्राज्ञं प्रमोदं मोदकप्रियं विघ्नकर्तं विघ्नान्तं विस्मयं विराटपतिं श्रीपतिं वाक्पतिं मधुरंगारिणं नमः आश्रितवत्सलाय नमः शिवप्रियाय नमः शेखरगाय नमः शाश्वताय नमः भवान्विताय भगवताय नमः भक्तजनेन भावगम्यं भवात्मजाय नमः अग्रगाय नमः मन्त्रपूजाय नमः श्यामीकरणाय नमः सर्वाय नमः सर्वोपजन सर्वकर्मणि नमः सर्वनेत्रं सर्वसिद्धिप्रदाय नमः सदासिद्धये नमः पञ्चाक्षराय नमः पार्वतीनन्दनाय नमः प्रभवे नमः कुमारगुरुवे नमः गुजरातभुजनाय नमः कान्तिमते नमः ज्योतिमते नमः कामिने नमः कवितावल्लभप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः महोदराय नमः महोदराय नमः महावीराय नमः मुद्रिणे नमः मंगलसूत्राय नमः ब्रह्मणाय नमः जय श्री नक्षत्रेण सिद्धं गगनसुतं गगनाधीशाय नमः गम्भीरं नमः वक्रेण नमः ज्योतिषाय नमः अग्रापदजित्प्रभवे नमः अभिसर्वदाय नमः मंगलप्रदाय नमः अव्यक्तरूपं पुष्करोक्तवारणाय नमः अग्रगण्याय नमः अग्रपूज्याय नमः अपाकृतपराक्रमाय नमः सत्यधर्मणाय नमः सत्यं नमः साराय नमः सर्वसंविदे नमः महेशाय नमः सुधाय नमः मणिकर्णेकाय समस्त देवतामूर्तये नमः कैहिष्टमे नमः ब्रह्मविद्यादानमूर्तये नमः जिष्णवे नमः विष्णुप्रियाय नमः भक्तजीविताय नमः जितमन्मदाय नमः ऐश्वर्यकारणेय नमः सतोदिताय नमः विश्वदृश्ये नमः विश्वरक्षावधानकृते नमः कल्याणपूर्वे नमः उन्मत्तवेशाय नमः हरिजये नमः समस्त जगदाधाराय नमः सर्वेश्वर्यप्रदाय नमः श्री विघ्नेश्वराय नमः निर्विघ्नगणपति देवताभ्यो नमः यथाशक्ति नामाय पूजां समर्पयामि लोकमाग्रापयामि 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 మీరు చూపించి పక్కన పాస్ చేయండి లోకమాగ్రాపయామి లోకదీపాన్ని హృదయాత్మను సమర్పయామి నైవేద్యం గ్రహముఖి చదవడమ్మా అది గ్రామ దగ్గర పెట్టించాలండి लोकमाग्रापयामि दीपं दर्शयामि जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की लोकमाग्रापयामि दीपं दर्शयामि साधक दीपं दर्शयामि दीपं नमस्कार साधक दीपं दर्शयामि धूपदीपं समर्पयामि नैवेद्यं गलमुखं निवेदयामि ओम भूर्भुवस्सुवहन्यत्तदतर्वरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात् सत्यमपि हिंजामि अमृतमस्तु अमृतमस्तु निर्विघ्नगणपतिदेवताभ्यो नमः गुडोपहारनिवेदयामि ओम गणेश स्वाहा गणेश स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि नियन्तुकेन्द्रे मध्ये मध्ये पानीयं समर्पयामि हस्तो प्रक्षामं पादौ प्रक्षामं व्याधिपर्यन्तं समर्पयामि देहायं जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की राजाय राजाय प्रसयदायिने नमः वयं वैष्णवाय नमः तमेकामाङ्गमगामाय मह्यं कामेश्वरो वैष्णवो ददातु कुबेराय वैष्णवाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्भागवन्तात्मन् ओं तत्सत्यं तत्सर्वं तत्पुराणः अन्तश्चरति भूतेषु गुहायां विश्वमुत्तिषु त्वं यज्ञः त्वं व्यक्तारः त्वं त्वं रुद्रः त्वं विष्णुः त्वं ब्रह्म त्वं प्रजापतिः तं दाता ज्योतिरसं तं ब्रह्मपूर्वोत्तरं तत्पुरुषाय वक्रतुण्डाय ज्योतिया वेदोक्तसुवर्णदिव्य మంత్రపుష్పాంజలిని సమర్పయామి గణపతికి నమస్కారం చేసుకొని ఆత్మప్రదక్షిణ నమస్కారం సమర్పయామి ఒక కాడల పువ్వు తీసుకొని గణపతి దగ్గర ఇట్లా అనండి గీతం ద్రావ్యామి నృత్యం వేసామి చక్రం వేయామి చామలం వేయామి ఆందోళనారోయం అశ్వానారోయం గజానారోయం సమస్త రాజోపచార గణపతి దగ్గర సమస్త రాజోపచార శక్తోపచార భక్తోపచార పూజ సమర్పయామి ఆ పువ్వు పక్కకు పెట్టుకోండి నేను చెప్పినప్పుడు దాంట్లో అనండి రాజోపచారం భక్తోపచారం चक्रवीजान चामरवीजान आंदोलिकानारोग्य अस्मानारोग्य गजानारोग्य समस्त राजोपचार भक्तोपचार भक्तोपचार पूजन समर्पयामि मंत्रहीन क्रियाहीन भक्तिहीन स्फूर्तितमयादेव श्री देवगणपति देवता सरस्वती एकत्रमस्ति परमेश्वरार्पणमस्तु जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की गणपति कलिंचना कलि पक्के पक्के यज्ञेन यज्ञमय जन्म देवास्थानि धर्माणि सतमान्यासं
క్షేమార్థం పునరాగమనాయక నమస్కారం చేసుకోండి. గణపతిని పక్కన పెట్టుకోండి. నవగ్రహాల చాట్ మీద కంప ఏమీ లేకుండా చూసుకోండి.